कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या प्रमाच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता स मां पातु सरस्वती भगवती निःशेषजाड्यापः हयगिरिनन्दिनि नन्दितमोदिनि विश्वविनोदिनि नन्दिनुते गिरिवरविंशशिरोधिनि वासिनि विष्णुविलासिनि जिष्णुनुते भगवति हेशिति कण्ठकुटुम्बिनि भूरिकुटुम्बिनि भूरिकृते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते ऐङ्कारासनगर्भितानलशिखाम् सौः क्लीं कलां बिभ्रतीम् सौवर्णाम्बरधारिणीं वरसुधां धौतां तरङ्गोज्ज्वलाम् वन्दे पुस्तकपाशाङ्कुशश्रद्धासुरोद्यत्कराम् तां बलां त्रिपुरां भजे त्रिनयनां षड्चक्रसंचारिणीम् मुक्ता विद्रुमहे मनीलधवळच्छायैर्मुखैः स्त्रीक्षणैः मुक्तामिन्दुनिबद्धरत्नमकुटां तत्त्वार्थवर्णात्मिकां गायत्रीं वरदाभयाङ्कुशकषां शुभ्रं कपालं गदां शङ्खं चक्रमधारविन्दयुगलां हस्तैर्वहन्तीं भजे।